ॐ अस्य प्रत्नामनुद्युतं शुक्रं दुह्रे अह्रायः पयः सहस्रसामृषिम् अयं सूर्य इवो पृद्रुगयं सरांसि धावति सप्त प्रवत आधिवम् अयं विश्वानि तिष्ठति पुनानो भुवनोपरि सोमो देवो न सूर्याः परिणो देवती इत एवाजा अर्षसि गोमातः पुनान इन्दविन्द्रयुः यवं नो अन्धास पुष्टं पुष्टं परिस्रवं सोम विश्वा च सौभागाम् इन्दो यथा तवस्तवो यथा ते जातमन्थासः निबर्हिषि प्रिये साधः उत नो गोविदस् विवित्पवस्व सोमन्थासां मक्षूता मे बिरहाभिः यो जिनातिन जीयाते हन्ति शत्रुमभीत्या सभावस्व सहस्रजित् परि सोमां ऋतं बृहदासु पवित्रे अर्षति। ओम।